गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुरेव महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। शुक्लां ब्रह्मविचारसारपरमाम् आज्ञां जगद्व्यापिनीं वीणापुस्तकधारिणीमभयदां जाड्यान्धकारापहाम् हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदाम्। नमः सर्वेभ्यः। जगति विद्यमानासु सर्वासु भाषासु प्राचीनतमेयं संस्कृतभाषा। वैदिकयुगे यया भाषया व्यवहारः प्राचलत्, यया भाषया देवताः भाषन्ते, यया भाषया महाकवयः महाकाव्यानि विरचयन्, यया भाषया भगवान् श्रीकृष्णः अर्जुनाय गीताम् उपादिशत्, यया च भाषया आदिकविना आदिकाव्यं विरचितं, सेयं संस्कृतभाषा वैदिककालात् सम्प्रति अपि गौरवमयी वरीवर्तते। अस्याः गौरवमय्याः संस्कृतभाषायाः महिमानं प्रचारयितुं प्रसारयितुं च संस्कृतसप्ताहः अनुष्ठीयते। श्रावणमासस्य पूर्णिमातिथिः संस्कृतदिवसत्वेन गण्यते। अस्यामेव पूर्णिमातिथौ रक्षाबन्धनोत्सवोऽपि अनुष्ठीयते। अस्याः पूर्णिमातिथेः पूर्वं विद्यमानान् 3 दिवसान् परञ्च विद्यमानान् 3 दिवसान् आदाय 7 दिवसान् व्याप्य संस्कृतसप्ताहः अनुष्ठीयते। वैदिकयुगे अस्यामेव पूर्णिमातिथौ वेदाध्ययनस्य आरम्भः उपनयनपूर्वकं भवति स्म। सम्प्रत्यपि क्वचित् गुरुकुलेषु सेयं रीतिः प्रचलन्ती वर्तते। संस्कृतसप्ताहे 7 दिवसान् व्याप्य विविधसंस्थाभिः नाटकं, गानं, काव्यपाठः इत्यादीनि विविधानुष्ठानानि आयोज्यन्ते। सम्प्रति अस्माभिः सारस्वतोपासकैः कश्चन आन्तर्जालीयकार्यक्रमः प्रकल्पितः। सेयं प्रकल्पना शुभाय भवतु इति श्रीशारदा सम्प्रार्थ्यते। अस्य कार्यक्रमस्य आरम्भः माङ्गलिकवैदिकमन्त्रोच्चारणेन भवतु इति धिया वैदिकमन्त्राणां समुच्चारणाय श्रीसौरभपोडेलः सम्प्रार्थ्यते। श्रीगुरुभ्यो नमः। हरिः ओम्। अथ ऋग्वेदीयं संज्ञानसूक्तम्। अस्य सूक्तस्य संवननः ऋषिः अनुष्टुभादीनि छन्दांसि परब्रह्म परमात्मा देवता ब्रह्मयज्ञजपे विनियोगः। हरिः ओम्। समिद्युवसे वृषन्नग्ने विश्वान्यर्य आ इढस्पदे समिध्यासे स नो वसून्याभर संगच्छध्वं संवदध्वं संवो मनांसि जानतां देवा भागं यथा पूर्वे संजानाना उपासते समानो मन्त्रसमिति समानि समानं मनस्सह चित्तमेषां समानं मन्त्रमभिमन्त्र एव समानेन वो हविषा जुहोमि समानि व आकूति समाना हृदयानि वः समानमस्तु वो मनो यथा वस्सु सहासति। हरिः ओम्। वैदिक मंत्रोच्चारणं कृतवते सौरभाय धन्यवादाः। पूर्वपठितसूक्तेऽस्मिन्
सर्वजनेषु साम्यस्यैव विधानमाम्नातं यच्च साम्प्रतिककाले नितरामपेक्षते। सम्प्रति संस्कृतभाषायाः माहात्म्यं, संस्कृतभाषायाः साम्प्रतिककाले उपयोगः इत्येतेषां विषयाणाम् आलोचनाय श्रीनयनः सम्प्रार्थ्यते। श्री गुरुभ्यो नमः। सर्वेभ्यः संस्कृतानुरागिभ्यः संस्कृतसप्ताहस्य हार्दिक अभिनन्दनानि व्याह्रियन्ते। अस्यां पुण्यतिथौ गङ्गाजलेन गङ्गापूजवत् संस्कृतभाषया निरूपितानि कानिचन वैज्ञानिकतत्त्वानि अत्र उपस्थाप्यन्ते। भारतभूमौ प्राचीनकालतः एव गणित, ज्योतिष, आयुर्वेद, खगोल विज्ञान, वास्तुविज्ञान, कृषि विज्ञान, पर्यावरण विज्ञान आदि विषये प्रभूतं ज्ञानं निबद्धं वर्तते। वृक्षाः प्राणवन्तः भवन्ति इत्यस्य आविष्कारकः जगदीशचन्द्र बसुमहोदयः इति अस्माभिः सर्वैरेव ज्ञायते, किन्तु तत् सहस्राधिकवर्षेभ्यः पूर्वमेव मनुस्मृतौ निरूपितं। तथा हि तमसा बहुरूपेण वेष्टिताः कर्महेतुना अन्तःसङ्गा भवन्त्येते सुखदुःखसमन्विताः। गणितशास्त्रे पाइथागोरस सिद्धान्त नाम्ना प्रचोदितोऽयं नियमः पाइथागोरसात् सहस्राधिकवर्षेभ्यः पूर्वमेव बौधायनेन आविष्कृतः। पाइथागोरस महोदयस्तु तस्य विस्तारमात्रं चकार। विभिन्नाकाराणां यज्ञवेदीनां निर्माणे एतस्य सिद्धान्तस्य उपयोगः क्रियते स्म। गणितशास्त्रं तु शून्यं विना शून्यमेव। वेदं विना यथा हिन्दुधर्मस्य कल्पनम् असम्भवं, तथैव शून्यं विना गणितशास्त्रस्य। शून्यस्य अवधारणा अपि सर्वप्रथमं संस्कृतवाङ्मये एव प्राप्यते। आधुनिकवैज्ञानिकैः पाइ इत्यस्य मूल्यं 3.1416926 इति निश्चितम्। आर्यभट्टस्य आर्यभटीयग्रन्थे पाइ इत्यस्य मूल्यं 3.1416 इति बहु पूर्वमेव निश्चितम्। तस्मिन्नेव ग्रन्थे आर्यभट्टः सर्वादौ प्रतिपादितवान् यत् पृथिवी सूर्यं परितः परिभ्रमति। चिकित्साशास्त्रे सम्प्रति तक् प्रत्यारोपणं प्लास्टिक् सर्जरी इति यद् उच्यते तदपि भारतीयानामेव आविष्कारः। सुश्रुतसंहितायां सर्वप्रथमं तक् प्रत्यारोपणस्य वर्णनं कृतं। कर्णाटके बेलूरे विद्यमानाः स्पर्शरहिताः स्तम्भाः, अनन्तपुरीस्थाः सप्तस्वरप्रभावाः मण्डपधाराः स्तम्भाः, देवलीस्थः लौहस्तम्भः, कोणार्क देवालयः इत्यादीनि भारतीयवास्तुविद्यायाः गरिमाणं प्रमाणीकुर्वन्ति। एकस्यां पत्रिकायाम् ऐन्स्टैन् महोदयः अवदत्, "You hail from India in the name of Indian philosophy, yet have not carried to learn Sanskrit. Come along, see my library, which treasures classics from Sanskrit, the Gita and other from Hindu philosophy. They are the main source of my inspirations and guidelines for the purpose of scientific investigations and formulations of theories." महान् दुःखस्य विषयः यद् भारतीय संस्कृतिः दर्शनञ्च महावैज्ञानिकस्य ऐन्स्टैन् महोदयस्यापि अनुप्रेरणा अस्ति, किन्तु केचन अल्पमतयः भारतीयाः आत्मानं वैज्ञानिकमन्यमानाः भारतीयसंस्कृतेः दर्शनस्य अवमाननं कुर्वन्ति। सम्प्रति अन्तरिक्षविज्ञानेपि संस्कृतभाषायाः महान् उपयोगः अस्ति। अन्ते एतदेव वक्तुमिच्छामि यद् यदि संस्कृतभाषां न जानीमः तर्हि तद्भाषया निबद्धं ज्ञानमपि ज्ञातुं न पारयामः। सम्प्रति केचन वदेयुः एकविंशशतके आधुनिककाले संस्कृतभाषया वाग्व्यापारो न सम्भवति। तान् प्रति कथयामि, अवसरः प्राप्तश्चेत् कर्णाटकराज्यस्य शिमोगामण्डलस्य माथुरग्रामं गच्छतु। तत्रत्याः अद्यापि अनया भाषया एव वाग्व्यापारं चालयन्ति। तेन तान् मनसा प्रणम्य वाग्व्यापारः अत्रैव समाप्यते। नमः संस्कृताय संस्कृतप्रचारकेभ्यश्च। संस्कृते ज्ञानराशिः इति विषयमादाय भाषणं कृतवते नयनाय धन्यवादाः। सत्यं हि तेनोक्तं, न हि किञ्चिदपि ज्ञानं वर्तते यत् संस्कृतशास्त्रादिषु नोपलभ्यते।
सर्वोपनिषदां सारभूतं गीताशास्त्रं भारतीयसंस्कृतौ मूर्धन्यस्थानं भजते। गीता हि अमृततुल्या भवति। तथा हि उक्तं सर्वोपनिषदो गावो दोग्धा गोपालनन्दनः पार्थो वत्सः सुधीर्भोक्ता दुग्धं गीतामृतं महत् इति। तादृशस्य महिमान्वितस्य गीताशास्त्रस्य 15 पाठाय श्रीनित्यगोपालः सम्प्रार्थते। ॐ पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्ब त्वामनुसन्दधामि। भगवद्गीते भवद्वेषिणीं वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। ॐ श्रीपरमात्मने नमः। अथ पञ्चदशोऽध्यायः। श्रीभगवानुवाच ऊर्ध्वमूलमधःशाखम् अश्वत्थप्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। अधश्चोर्ध्वं प्रसृतास्तस्य शाखा गुणप्रवृद्धा विषयप्रवालाः। अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके। न रूपमस्येह तथोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा। अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन छित्त्वा ततः पदं तत्परिमार्गितव्यै यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये। यतः प्रवृत्तिः प्रसृता पुराणे निर्मानमोहाजितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्विमुक्ताः सुखदुःखसंज्ञैः गच्छन्ति मूढाः पदमव्ययं तत्। न तद्भासयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम। ममैवांशो जीवलोके जीवभूतः सनातनः। मनःषष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति। शरीरं यदवाप्नोति यच्चाव्युत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात्। श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते। उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः। यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानो नैनं पश्यन्त्यचेतसः। यदादित्यगतं तेजो जगद्भासयतेऽखिलं यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकम्। ग्रामाविश्य च भूतानि धारयाम्यहमोजसा पुष्णामि चौषधिः सर्वाः सोमो भूत्वा रसात्मकः। अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधं सर्वस्य चाहं हृदि सन्निविष्टो मत्तस्मृतिर्ज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृद्वेदविदेव चाहं। द्वाविमो पुरुषो लोके क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते। उत्तमः पुरुषस्त्वन्यः परमात्मेत्युदाहृतः
यो लोकत्रयमाविश्य बिभर्तव्यय ईश्वरः यस्मात्क्षरमतीतोऽहम् अक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः यो मामेवमसम्मूढो जानाति पुरुषोत्तमं स सर्वविद्भवति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदमुक्तं मया नघ एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगो नाम पञ्चदशोऽध्यायः। श्रीमद्भगवद्गीतायाः पुरुषोत्तमयोगाख्यपञ्चदशाध्यायस्य पाठं कृतवते नित्यगोपालाय धन्यवादाः। सम्प्रति उपनिषदां माहात्म्यस्य आलोचनाय देवज्योतिकुण्डुः सम्प्रार्थ्यते। सर्वेभ्यः नमांसि। वयं सर्वेपि उपनिषत् इति शब्देन सह परिचिताः स्मः। उपनिषत् इति शब्दः वेदान्तशास्त्रसम्बद्धम् इति आपाततः अस्माभिः ज्ञायते, किन्तु वस्तुतः कः अर्थः अस्य शब्दस्य, कथम् अयं शब्दः निष्पद्यते, किं वा अवगम्यते अनेन शब्देन इति ज्ञातव्यम्। उपनिषत् इति स्त्रीलिङ्गान्तः कश्चित् शब्दः, वेदान्तः एव उपनिषत् इति उच्यते। अद्यत्वे केचन उपनिषद्ग्रन्थाः अतिप्रसिद्धाः, यथा कठोपनिषत्, केनोपनिषत् इत्यादि। किन्तु तेषु उपनिषद्ग्रन्थेषु के तावत् प्रसिद्धाः, किञ्च तत्र वर्णितं, किं ते पठनीयाः उत न, पठनेन कः लाभः स्यात्, किं फलं तत्र भवेत् इति वयं न जानीमः। अतः सम्प्रति उपनिषदः माहात्म्यम् इति विषयम् आधारीकृत्य संक्षेपेण किञ्चित् अवगच्छामः। तत्रादौ वयम् उपनिषत् शब्दस्य अर्थं, व्युत्पत्तिं च पश्यामः। उपनिषत् शब्दस्य अर्थः भवति वेदान्तः इति। पुनश्च उपनिषत् पराविद्या इत्यपि कथ्यते। विद्वत्सम्प्रदाये ब्रह्मविद्या इत्यपि अस्याः अपरं नाम। अस्य शब्दस्य व्युत्पत्तिः एवमस्ति: उपपूर्वकात् निपूर्वकात् सद्धातोः उपनिषत् शब्दः निष्पद्यते इति। अत्र यः सद्धातुः अस्ति धातुपटे, स धातुः षड्लै विशरणगत्यवसादनेषु इति अस्ति। तत्र विशरणं नाम हिंसनं, नाशनं वा, गतिर्नाम गमनम्, अवसादनं नाम शैथिल्यं। कस्य नाशः विशरणशब्देन उच्यते? तद्धि अविद्यादेः संसारबीजस्य नाशः। संसारबीजम् अविद्यादि, तस्य नाशः क्रियते। तत्र प्रमाणमस्ति निचाय्यतं मृत्युमुखात् प्रमुच्यते इति। गतिशब्देन गमनं यदुक्तं तत् कुत्र गमनं? तदुच्यते ब्रह्मप्रतिगमनं। ब्रह्मप्राप्तो विरजोऽभूद्विमृत्युः इति श्रुतिस्तत्र मानम्। अवसादनशब्देन शैथिल्यमुच्यते। कस्य शिथिलता? लोकान्तरे पौनःपुन्येन प्रवृत्तिशैथिल्यम् इति अवसादनार्थः। स्वर्गलोका अमृतत्वं भजन्ते इति कठोपनिषदुक्तश्रुतिः तत्र मानम्। पुनश्च उपनिषद् एव श्रुतिप्रस्थानमुच्यते। वस्तुतः प्रस्थानत्रयम् अस्ति: श्रुतिप्रस्थानं, स्मृतिप्रस्थानं, न्यायप्रस्थानं चेति। श्रुतिप्रस्थानमेव उपनिषत्, स्मृतिप्रस्थानं भगवद्गीता, न्यायप्रस्थानं ब्रह्मसूत्रम् इत्युच्यते। अद्यत्वे केचन प्रसिद्धाः उपनिषद्ग्रन्थाः प्राप्यन्ते इति अस्माभिः ज्ञायते। किन्तु ताः एव केवलम् उपनिषद्ग्रन्थाः पूर्वकालेषु अपि आसन्? न, अद्यत्वे प्राप्ताभ्यः अपि उपनिषद्ग्रन्थेभ्यः अधिकसङ्ख्यकाः ताः आसन्। विविधग्रन्थेषु तासां संख्याविषये विविधप्रमाणानि प्राप्यन्ते। तेषु प्रमाणेषु एव क्वचित् श्रूयते
सर्वोपनिषदां मध्ये सारम् अष्टोत्तरं शतम् इति। एतासु अपि अष्टोत्तरशतसङ्ख्यकासु 10 एव अतिप्रसिद्धाः। तद्विषये उच्यते ईशकेन कठप्रश्नमुण्डमाण्डूक्यतित्तिरिः ऐतरेयञ्च छान्दोग्यं बृहदारण्यकं तथा। अत्र ऐतरेयोपनिषत् ऋग्वेदस्य सामवेदस्य अस्ति, छान्दोग्योपनिषत् केनोपनिषत् इति, कृष्णयजुर्वेदस्य तैत्तरीयोपनिषत् कठोपनिषत् इति, शुक्लयजुर्वेदस्य बृहदारण्यकोपनिषत् ईशावास्योपनिषत् इति, पुनश्च मुण्डकोपनिषत् माण्डूक्योपनिषत् प्रश्नोपनिषत् इति उपनिषत्त्रयम् अथर्ववेदस्य इति अवगन्तव्यम्। एताः 10 उपनिषदः व्यतिरिच्य अपि प्रसिद्धाः अपि सन्ति उपनिषदः काश्चन, यथा श्वेताश्वतरोपनिषत्। एतादृशानां बह्वीनाम् उपनिषदां नामानि अस्माभिः ज्ञायन्ते, किन्तु तासां प्रामाणिकत्वं नास्ति। यथा कलिसन्तरणोपनिषत् इति काचित् उपनिषत् श्रूयते, किन्तु एतादृशानाम् उपनिषदां प्रामाण्यं नास्ति इति कारणात् ताः मुख्योपनिषत्सु न गण्यन्ते। 10 एव केवलं मुख्याः इति सामान्यतया उच्यते। करुणामयी श्रुतिः विविधानि कठिनतत्त्वानि कथाच्छलेन अस्मभ्यम् उपदिशति। क्वचित् प्रश्नवचनेन, क्वचित् गुरुशिष्यसंवादद्वारा, क्वचित् वा उपदेशद्वारा तादृशानां तत्त्वानाम् अवगमः भवति। यथा प्रश्नोपनिषदि प्रश्नप्रतिवचनरूपेण उपनिषत्तत्त्वम् अस्माभिर्ज्ञायते। कठोपनिषदि यमनचिकेतसोः संवादद्वारा, अन्यत्रापि उपनिषत्सु प्रश्नप्रतिवचनेन वा उपदेशद्वारा वा तत्त्वम् अस्माभिः ज्ञायते। तत्र वस्तुतः वेदान्तस्य मूलभूतं सर्वं वर्णितमस्ति। यथा ब्रह्म नित्यशुद्धबुद्धमुक्तसत्यस्वभावविशिष्टमित्युच्यते। पुनश्च स वा अयमात्मा ब्रह्मविज्ञानमयः मनोमयः प्राणमयः इत्यादि बृहदारण्यकोपनिषदि श्रूयते। एवं ब्रह्मणः वस्तुतः स्वरूपं किम् इति सर्वमेव उपनिषत्सु प्रतिपाद्यते। अत एव उपनिषत् पठनेन वयम् अस्माकमेव स्वरूपं ज्ञातुं शक्नुमः। एवम् अत्र उपनिषद् माहात्म्यं संक्षेपेण वर्णितं। सर्वेभ्यः नमः। उपनिषदः माहात्म्यं प्रतिपादयते देवज्योतये धन्यवादाः। तत्र उपनिषत् शब्दार्थः, काः उपनिषदः सन्ति, तासु काः विशिष्य प्रचलिताः उपनिषदः सन्ति इत्येते विषयाः तेन सुष्ठु प्रतिपादिताः। सम्प्रति उपनिषत् पाठाय अनुपममाइतिः सम्प्रार्थ्यते। अथ शुक्लयजुर्वेदीयायुषोपनिषत्। हरिः ओम्। पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। ॐ ईशावास्यमिदं सर्वं यत्किञ्च जगत्याञ्जगत् तेन त्यक्तेन भुञ्जीथा मा गृधः कस्य स्वित्थनम्। पूर्वन्नेवेह कर्माणि जिजीविषच्छतं समाः एवं त्वयेनान्यथेतोऽस्ति न कर्म लिप्यते नरे। असुर्यानाम ते लोका अन्धेन तमसावृताः तांस्ते प्रेत्या हि गच्छन्ति ये के चात्महनो जनाः। अनिजदेकं मनसो जवीयो नैनत्ते वा आप्नुवन् पूर्वमर्षत् तद्धावतोऽन्यानत्येति तिष्ठत् तस्मिन्नपो मातरिश्वा दधाति तदेजति तन्नेजति तद्दूरे तद्वन्तिके। अदन्तरस्य सर्वस्य
अदु सर्वस्यास्य बाह्यतः यस्तु सर्पाणि भूतानि आत्मन्येवानुपश्यति सर्पभूतेषु चात्मानं ततो न विजिगुप्सते यस्मिन् सर्पाणि भूतान्यात्मैवाहुत्विजानतः अत्र को मोहः कः शोक एकत्वमनुपश्यतः सपर्यगाच्छुक्रमकायम् अप्रणमश्नाविरं शुद्धमपापविद्धं कविर्मनीषि परिभस्वयंभू याथा तथ्यतोऽर्थान् विदधाच्छाश्वतीभ्यः समाभ्यः अन्धन्तमप्रविशन्ति ये विद्यामुपासते अतो भूय इव ते तमो य उविद्यायां रताः अन्यदेवाहुर्विद्यया इति शुश्रुमधीराणां येनस्तद्विचचक्षिरे विद्याञ्च यस्तद्वेदोभयं सः अविद्यया मृत्युं तीर्त्वा विद्ययामृतमश्नुते अन्धन्तमप्रविशन्ति ये सम्भूतिमुपासते अतो भूय इव ते तमो य उसम्भूत्यां रताः अन्यदेवाहुस्सम्भवात् अन्यदाहुरसम्भवा इति शुश्रुमधीराणां येनस्तद्विचचक्षिरे सम्भूतिं च विनाशं च यस्तद्वेदोऽहं सः विनाशेन मृत्युं तीर्त्वा सम्भूत्यामृतमश्नुते हिरण्मयेन पात्रेण सत्यस्यापिहितं मुखम् अत्वं पूषन्न पावृणु सत्यधर्माय दृष्टये पूषन्नेकर्षे यमसूर्यप्राजापत्य व्यूहरश्मिन् समूहतेजः यत्ते रूपं कल्याणतमं तत्ते पश्यामि योऽसावसो पुरुषस्सोऽहमस्मि वायुरनिरममृतमथेदं भस्मान्तं शरीरम् ॐ क्रतो स्मर कृतं स्मर क्रतो स्मर कृतं स्मर अग्नेनयस्सुपथाराय अस्मान् विश्वानि देवपयुनानि विद्वान् युध्यस्पज्जुहुरानमेनो भूयिष्ठान्ते नम उक्तिं विधेम ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्तिः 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 हरिः ॐ ईशावास्योपनिषदः पाठं कृतवते अनुपमाय धन्यवादाः। इयम् ईशावास्योपनिषत् शुक्लयजुर्वेदीया भवति। इयञ्च उपनिषत् मन्त्रोपनिषत् इत्यपि उच्यते, यतोहि इयम् उपनिषत् शुक्लयजुर्वेदस्य संहिताभागे आम्नाता अस्ति। सम्प्रति संस्कृतगीताय सैकतमोहान्तः सम्प्राप्तः। अवनितलं पुनरवतीर्णा स्यात् अवनितलं पुनरवतीर्णा स्यात् संस्कृतगङ्गाधारा धीरभगीरथवंशोऽस्माकं धीरभगीरथवंशोऽस्माकं वयं तु कृतनिर्धारा वयं तु कृतनिर्धारा अवनितलं पुनरवतीर्णा स्यात् संस्कृतगङ्गाधारा धीरभगीरथवंशोऽस्माकं वयं तु कृतनिर्धारा वयं तु कृतनिर्धारा निपततु पण्डितहरशिरसि प्रवहतु नित्यमिदं वचसि निपततु
वन्दितहरशिरसि प्रवहतु नित्यमिदं वचसि प्रविशतु वैयाकरणमुखं प्रविशतु वैयाकरणमुखं पुनरपि वहता जनमनसि पुत्रसहस्रं समुद्धृतं स्यात् पुत्रसहस्रं समुद्धृतं स्यात् यान्तु च जन्मविकारा धीरभगीरथवंशोऽस्माकं धीरभगीरथवंशोऽस्माकं वयं तु कृतनिर्धारा वयं तु कृतनिर्धारा अवनितलं पुनरवतीर्णा स्यात् संस्कृतगङ्गाधारा धीरभगीरथवंशोऽस्माकं वयं तु कृतनिर्धारा वयं तु कृतनिर्धारा ग्रामं ग्रामं गच्छामः संस्कृतशिक्षां यच्छामः ग्रामं ग्रामं गच्छामः संस्कृतशिक्षां यच्छामः सर्वेषामपि तृप्तिहितार्थं सर्वेषामपि तृप्तिहितार्थं स्वक्लेशं न हि गणयेम कृते प्रयत्ने किं न लभेत कृते प्रयत्ने किं न लभेत एवं सन्ति विचारा धीरभगीरथवंशोऽस्माकं धीरभगीरथवंशोऽस्माकं वयं तु कृतनिर्धारा वयं तु कृतनिर्धारा अवनितलं पुनरवतीर्णा स्यात् संस्कृतगङ्गाधारा धीरभगीरथवंशोऽस्माकं वयं तु कृतनिर्धारा वयं तु कृतनिर्धारा या माता संस्कृतिमूला यस्या व्याप्तिः सुविशाला या माता संस्कृतिमूला यस्या व्याप्तिः सुविशाला वाङ्मयरूपा सा भवतु वाङ्मयरूपा सा भवतु लसतु चिरं सा वाङ्माता सुरवाणीं जनवाणीं कर्तुम् सुरवाणीं जनवाणीं कर्तुं यता मही कृतिशूरा धीरभगीरथवंशोऽस्माकं धीरभगीरथवंशोऽस्माकं वयं तु कृतनिर्धारा वयं तु कृतनिर्धारा अवनितलं पुनरवतीर्णा स्यात् संस्कृतगङ्गाधारा धीरभगीरथवंशोऽस्माकं धीरभगीरथवंशोऽस्माकं वयं तु कृतनिर्धारा वयं तु कृतनिर्धारा वयं तु कृतनिर्धारा वयं तु कृतनिर्धारा संस्कृतगीतं गीतवते
सैकताय धन्यवादाः। सत्यं हि तत्रोक्तम् अवनितलं पुनः अवतीर्णा स्यात् संस्कृतगङ्गाधारा धीरभगीरथवंशः अस्माकं वयं तु कृतनिर्धाराः इति। सम्प्रति शान्तिमन्त्रपाठेन अस्य कार्यक्रमस्य समाप्तिं कुर्मः। ॐ आप्यायन्तु ममाङ्गानि वाक्प्राणश्चक्षुश्रोत्रमथो बलमिन्द्रियाणि च सर्वाणि सर्वं ब्रह्मोपनिषदं माहं ब्रह्म निराकुर्यां मा ब्रह्म निराकरोद निराकरणमस्त्वनिराकरणं मे अस्तु तदात्मनि निरते य उपनिषत्सु धर्मास्ते मयि सन्तु ॐ शान्तिः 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 हरिः ॐ तत्सत्।